पृथिव्यां त्रिरत्नानि पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम् जलमन्नं सुभाषितम् मूढै पाषाणखण्डेषु मूढै पाषाणखण्डेषु रत्नसंज्ञा विधीयते क्षमावशे कृतिर्लोके क्षमावशे कृतिर्लोके क्षमया किं न साध्यते क्षमया किं न साध्यते शान्ति खड्गः करे यस्य शान्ति खड्गः करे यस्य किं करिष्यति दुर्जनः किं करिष्यति दुर्जनः आलस्यं हि मनुष्याणाम् शरीरस्थो महान् रिपुः नास्त्युद्यं समो बन्धुः कृत्वायं नावसीदति नीलाम्बुजश्यामलकोमलाङ्गं सीता समारोपितवान् भागम् पाणौ महासायक चारुचापम् नमामि रामं रघुवंशनाथम्